एकसप्ततितमः सर्गः। अतिकायवधः। स्वबलं यथितं दृष्ट्वा तुमलं रोमहर्षणं भ्रातॄंश्च निहतान् दृष्ट्वा शक्रतुल्यपराक्रमान् पितृव्यौचापि सन्दृश्य समरे सन्निषोदितौ युद्धेनोन्मत्तं च मत्तं च भ्रातरौ राक्षसर्षभौ चूकोपचमहातेजा ब्रह्मदत्तवरो युधि अतिकायो दृसङ्काशो देवदानवदर्पः स भास्करसहस्रस्य सङ्घातमिव भास्वरं रथमास्थाय शक्रारिराभितुद्राव वानरान् स विस्फार्य महच्चापं किरीटे मृष्टकुण्डलः नाम विश्रावयामास ननाद च महास्वनं तेन सिंहप्रणादेन नाम विश्रावणेन च ज्याशब्देन च भीमेन त्रासयामास वानरान् ते दृष्ट्वा देहमामात्म्यं कुम्भकर्णोऽयमुत्थितः भयार्ता वानराः सर्वे संश्रयन्ते परस्परं ते तस्य रूपमालोक्य यथा विष्णोस्त्रिविक्रमे भूयाद्वानरयूथास्ते विद्रवन्ति ततस्ततः तेऽतिकायं समासाद्य वानरा मूढचेतसः शरण्यं शरणं जग्मुः लक्ष्मणग्रजमाहवे ततोऽतिकायं काकुत्स्थो रणस्थं पर्वतोपमं तदर्श धन्विनं दूरात् कर्जयन्तं कालमेघवत् सतं दृष्ट्वा महाकायं राघवस्थो विसिष्मये वानरान् सान्त्वयित्वाथ विभीषणमुवाचः कोसो पर्वतसङ्काशो धनुष्मान् हरिलोचनः युक्ते हयसहस्रेण विशाले स्यन्दने स्थितः य एषा निशितैः शूलैः सुतीक्ष्णैः प्रासतोमरैः अर्चिष्मद्भिर्वृतो भाति भूतैरिव महेश्वरः कालजिह्वा प्रकाशाभिर्य एषोऽति विराजते आवृतो रथशक्तिभिर्विद्युद्भिरिवतो यदः धनोंषि चास्य सज्जानि हेमपृष्ठानि सर्वशः शोभयन्ति रतश्रेष्ठं शक्रचाप इवाम्बरं क एष रक्षः शार्दूलो रणभूमिं विराजयन् अभ्येति रथिनां श्रेष्ठो रथेनादित्यतेजसा ध्वजशृङ्गप्रतिष्ठेन राहुणाभिविराजते सूर्यरश्मिर्निभैर्बाणैर्दिशो दश विराजयन् त्रीणतं मेघनिर्ह्रादं हेमपृष्ठमलङ्कृतं शातक्रतुद्धनुः प्रख्यं धनुश्चास्य विराजते सध्वजः सपताकश्च सानुकर्षो महारथः चतुस्सादिसमायुक्तो मेघस्थनितनिस्वनः विंशतिर्दशचाष्टौ च तूण्योऽस्य रथमास्थिताः कार्मुकानि च भीमानि ज्याश्च काञ्चनपिङ्गलाः द्वौ च खड्गौ रथगतौ पार्श्वस्थौ पार्श्वशोभितौ चतुर्हस्ततरयुक्तौ व्यक्तहस्तदशायतौ रक्तकण्ठगुणो धीरो महापर्वतसन्निभः कालः कालमहावक्त्रो मेघस्थ इव भास्करः काञ्चनाङ्गदनद्दाभ्याम्बुजाभ्यामेष शोभते शृङ्गाभ्यामिव तुङ्गाभ्यां हिमवान् पर्वतोत्तमः कुण्डलाभ्यां तु यस्यैतद्भाति वक्त्रं शुभेक्षणं पुनर्वस्वन्तरगतं पूर्णबिम्बमिवैन्दवम् आचक्ष्व मे महाबाहो त्वमेनं राक्षसोत्तमं यन्दृष्ट्वा वानराः सर्वे भयार्ता विद्रुतादिशः सपृष्ठो राजपुत्रेण रामेणामित तेजसा आचचक्षे महातेजा राघवाय विभीषणः दशग्रीवो महातेजा राजा वैश्रवणानुजः भीमकर्मा महोत्साहो रावणो राक्षसाधिपः तस्यासीद्वीर्यवान् पुत्रो रावणप्रतिमोरणे वृद्धसेवी श्रुतिधरः सर्वास्त्रविदुषाम्बरः आचपृष्ठे रथे नागे खड्गे धनुषि कर्मणे भेदे सान्त्वे च दाने च नये मन्त्रे च सम्मतः यस्य बाहु समाश्रित्य लङ्का वसति निर्भया तनयं धान्यमालिन्य अतिकायमिमं विदुः एतेनाराधितो ब्रह्मा तपसा भावितात्मना अस्त्राणि चाप्यवाप्तानि रिपवश्च पराजिताः सुरासुरैरवध्यत्वं दत्तमस्यै स्वयंभुवा एतच्च कवचं दिव्यं रतश्चैषोर्वकभास्वरः एतेन शतशो देवा दानवाश्च पराजिताः रक्षितानि च रक्षांसि यक्षाश्चापि निषोदिताः वज्रं विष्ठम्भितं येन बाणैरिन्द्रस्य धीमतः पाशः सलिलराजस्य रणे प्रतिहतस्तथा एषोऽतिकायो बलवान् राक्षसान्नामथर्षभः रावणस्य सुतो धीमान् देवदानवदर्पः ततस्मिन् क्रेतां यत्नः क्षिप्रं पुरुषपुङ्गव पुरा वानरसैन्यानि क्षयन्नयति सायकैः ततोऽतिकायो बलवान् प्रविश्य हरिवाहिनीं विस्फारयामास धनुर्ननाद च पुनः पुनः तं भीमवपुषं दृष्ट्वा रतस्थं रथिनामरम् अभिपेतुर्महात्मानो ये प्रधानावनौकसः कुमुदो द्विविदो मैन्दो नीलः शरभ एव च पादपैर्गिरिशृङ्गैश्च युगपत् समभिद्रवन् तेषां वृक्षांश्च शैलांश्च शरैः काञ्चनभूषणैः
अतिकायो महातेजाश्चिच्छेदास्त्रविदाम्बरः तांश्चैव सर्वान् स हरीन् शरैः सर्वायसैर्बलि विव्यादाभिमुखान् सङ्ख्ये भीमकायो निशाचरः तेऽर्दिता बाणवर्षेण भग्नगात्राः प्लवङ्गमाः न शेकुरुति कायस्य प्रतिकार्तुं महारणे तत्सैन्यं हरिवीराणां त्रासयामास राक्षसः मृगयूथमिव क्रुद्धो हरिर्यौवनपि दर्पितः स राक्षसेन्द्रो हरिसैन्यमध्ये नायुध्यमानं निजघान कञ्चित् उपेत्य रामं सधनुःकलापि सगर्वितं वाक्यमिदं बभाषे राते स्थितोऽहं शरचापपाणिर्न प्राकृतं काञ्चन योधयामि यश्चापि कश्चिद्व्यवसाययुक्तो ददातु मे क्षिप्रमहिहाद्ययुद्धं तत्तस्य वाक्यं ब्रवतो न शम्य चुकोपसो मित्रिरामित्रहन्ता आमृष्यमाणश्च समुत्पपाता दग्राहं चापं च ततः स्मयित्वा क्रुद्धः सौमित्रिरुत्पत्त्या तूणादाक्षिप्यसायका पुरस्तादतिकायस्य विचकर्ष महद्धनुः पूरयन् स महीं शैलानाकाशं सागरन्दिशः ज्याशब्दो लक्ष्मणस्योग्रस्त्रासयन् रजनीचरान् सौमित्रेश्चापनिर्घोषं श्रुत्वा प्रतिभयन् तदा विसिष्मये महातेजा राक्षसेन्द्रात्मजो बलि अथातिकायः कुपितो दृष्ट्वा लक्ष्मणमुत्थितम् आदाय निशितं बाणमिदं वचनमब्रवीत् बालस्त्वमसि सौमित्रे विक्रमेष्विचक्षणः गच्छ किं कालसदृशं मां योधयितुमिच्छसि न हि मद्बाहुसृष्टानामस्त्राणां हिमवानपि सोढुमुत्सहते वेगमन्तरिक्षमथोमिहि सुखप्रसुप्तं कालाग्निं निबोधयितुमिच्छसि न्यस्य चापं निवर्तस्व मां प्राणान् जहिमुत्कतः अथवा त्वं प्रतिष्ठब्धो न निवर्तितुमिच्छसि तिष्ठ प्राणान् परित्यज्य खमिष्यसि यमक्षयं पश्य मे निशितान् बाणानरिदर्पनिषूदनान् ईश्वरायुध सङ्काशास्तप्तकाञ्चनभूषणान् येष ते सर्पसङ्काशो बाणः पास्यति शोणितं मृगराज इव क्रुद्धो नागराजस्य शोणितम् इत्येवमुक्त्वा संक्रुद्धः शरं धनुषि सन्दथे श्रुत्वातिकायस्य वचः सरोषं सगर्वितं संयति राजपुत्रः स सञ्चुकोपातिबलो मनस्वी उवाच वाक्यञ्च ततो महार्थं न वाक्यमात्रेण भवान् प्रधानो न कथनात् सत्पुरुषा भवन्ति मयि स्थिते धन्विनी बाणपाणौ निदर्शयस्वात्मबलं दुरात्मन् कर्मणा सूचयात्मानं न विकथितुमर्हसि पौरुषेण तु यो युक्तः स तु शूर इति स्मृतः सर्वायुधसमायुक्तो धन्वी त्वं रथमास्थितः शरैर्वा यदि वाप्यस्वैर्दर्शयस्व पराक्रमं ततः शिरस्थे निशितैः पातयिष्याम्यहं शरैः मारुतः कालसम्पक्वं वृत्तातालफलं यथा अद्य ते मामका बाणास्तप्तकाञ्चनभूषणाः वास्यन्ते रुधिरं गात्राद् बाणशल्यान्तरोत्थितं बालोऽयमिति विज्ञाय न मावज्ञातमर्हसि बालो वा यदि वा वृद्धो मृत्युञ्जानीहि संयुगे बालेन विष्णुना लोकास्त्रयः क्रान्तास्त्रिभिः क्रमैः इत्येवमुक्त्वा संक्रुद्धः शरान् धनुषि सन्दधे लक्ष्मणस्य वचः श्रुत्वा हेतुमत् परमार्थवित् अतिकायः प्रचक्रोथ बाणं चोत्तममाददे ततो विद्याधरा भूता देवा दैत्या महर्षयः कुह्यकाश्च महात्मानस्तद्युद्धं द्रष्टुमागमन् ततोऽतिकायः कोपितश्चापमारोप्य लक्ष्मणाय प्रजक्षेप संक्षिपन्निवचाम्बरं तमापदन्तं नशितं शरमाशीविषोपमम् अर्धचन्द्रेण चिच्छेद लक्ष्मणः परवीरः तन्निकृत्तं शरं दृष्ट्वा कृत्तभोगमिवोरगम् अतिकायो भृशङ्क्रुद्धः पञ्चबाणान् समाददे तान् शरान् सम्प्रजक्षेप लक्ष्मणाय निशाचरः तान् प्राप्तान् शरैस्तीक्ष्णैश्चिच्छेद भरतानुजः स तान् छित्त्वा शरैस्तीक्ष्णैर्लक्ष्मणः परवीरः आददे निशितं बाणं ज्वलन्तमिव तेजसा तमादाय धनुश्रेष्ठे योजयामास लक्ष्मणः विचकर्ष च वेगेन विसृज च वीर्यवान् पूर्णायतविसृष्टेन शरेण नदपर्वणा ललाटे राक्षसश्रेष्ठमाजघान स वीर्यवान् स ललाटे तरोमग्नस्तस्य भीमस्य राक्षसः तादृशे शोणितेनाक्तः पन्नगेन्द्र इवाचले राक्षसः प्रचकम्पे च लक्ष्मणेषु प्रपीडितः रुद्रबाणहतं घोरं यथा त्रिपुरगोपुरं चिन्तयामास चाश्वस्य विमृशस्य च महाबलः साधु बाणनिपातेन श्लाघनीयोऽसि मे रिपुः विधायैनं विनम्यास्यं नियम्य च उजाबुभौ स रथोपस्थमास्थाय रथेन प्रचचारः एकं त्रीन् पञ्चसप्तेति सायकान् राक्षसर्षभः आददे सन्दधे चापि विचकर्षोत्ससर्ज च
ते बाणाः कालसङ्काशा राक्षसेन्द्रधनुश्च्युताः हेमपुङ्खा रविप्रख्याश्चक्रुर्दीप्तमिवाम्बरम् ततस्तान् राक्षसोत्सृष्टान् शरोघान् राघवानुजः असम्भ्रान्तः प्रचिच्छेदा निशितैर्बहुभिश्शरैः तान् शरान् युधि सम्प्रेक्ष्य निकृत्तान् रावणात्मजः चुकोप त्रिदशेन्द्रारिर्जग्राह निशितं शरम् स सन्धाय महातेजास्तम्बाणं सहसोत्सृजत् ततः सौमित्रमायान्तमाजघानस्तनान्तरे अतिकायेन सौमित्रिस्ताडितो युधि वक्षसि शुस्राव रुधिरं तीव्रं मदं मत्तमिव द्विपः स चकार तदात्मानं मिषल्यं सहसा विभुः जग्राह च शरं तीक्ष्णमस्त्रेणापि च सन्दधे अग्नेयेन तदास्त्रेण योजयामास सायकं स जज्वाल तदा बाणो धनुष्यस्य महात्मनः अतिकायोऽपि तेजस्वी सौरमस्त्रं समाददे तेन बाणं भुजगाभं हेमपुङ्खमयोजयत् तदस्त्रं ज्वलितं घोरं लक्ष्मणः शरमाहितम् अतिकायाय चिक्षेप कालदण्डमिवान्तकः आग्नेयेनाभिसंयुक्तं दृष्ट्वा बाणं निशाचरः उत्ससर्ज तदा बाणं दीप्तं सूर्यास्त्रयोजितं तावुभावम्बरे बाणावन्योन्यमभिजघ्नुतुः तेजसा सम्प्रदीप्ताग्रौ क्रुद्धाविव भुजङ्गमौ तावन्योन्यं विनिर्दह्य पेततुः पृथिवीतले निरर्चिषौ भस्मकृतौ न भ्राजेते शरोत्तमौ ततोऽतिकायः सङ्क्रुद्धस्त्वस्त्रमेषिकमुत्सृजत् तत्प्रचिच्छेद सौमित्रिरस्त्रेण इन्द्रेण वीर्यवान् ऐषीकं निहतं दृष्ट्वा रुषितो रावणात्मजः याम्येनास्त्रेण सङ्क्रुद्धो योजयामास सायकम् ततस्तदस्त्रं चिक्षेप लक्ष्मणाय निशाचरः वायव्येन तदस्त्रेण निजघानस लक्ष्मणः अथैनं शरदाराभिर्दाराभिरिवतो यदः अभ्यवर्षत् सुसंक्रुद्धो लक्ष्मणो रावणात्मजं तेतिकायं समासाद्य कवचे वज्रभूषिते भग्नाग्रशल्या सहसा पेतुर्बाणामहीतले तान् मोघानभिसम्प्रेक्ष्य लक्ष्मणः परवीरः अभ्यवर्षन्महर्षूणां सहस्रेण महायशाः स वृष्यमाणो बाणोघैरतिकायो महाबलः अवध्य कवचः सङ्ख्ये राक्षसो नैव विव्यथे शरं चाशे विशाकारं लक्ष्मणाय व्यपासृजत् स तेन विद्धा सौमित्रिर्मर्मदेशे शरेणः मुहूर्तमात्रं निस्संज्ञो ह्यपवच्छत्रुतापनः ततः संज्ञामुपालभ्य चतुर्भिः सायकोत्तमैः निजघान हयान्सङ्ख्ये सारथिं च महाबलः द्वाझस्योन्मथनं कृत्वा शरवर्षैररिन्दमः असम्भ्रान्तः स सौमित्रिः तान् शरान् अभिलक्षितान् मुमोच लक्ष्मणो बाणान् वदार्थं तस्य रक्षसः न शशाकरुजं कर्तुं युधि तस्य शरोत्तमः आथेनमभ्युपागम्य वायुर्वाक्यमुवाचः ब्रह्मदत्तवरो ह्येषा अवध्यकवचावृतः ब्राह्मेणास्त्रेण बिन्धेन मेषवध्यो हि नान्यथा अवध्य एष हिन्येषामस्त्राणां कवचो बलि ततस्तु वायोर्वचनं निशम्य सौमित्रिरिन्द्रप्रतिमानवीर्यः समाददे बाणवमोघवेगं तद्भ्राममस्त्रं सहसा नियोज्य तस्मिन् महास्त्रे तु नियोज्यमाने सौमित्रिणा बाणवरेषिताग्रे दिशश्च चन्द्रार्कमहाग्रहाश्च नाभश्च तत्रास चचारचोर्वि तं ब्रह्मणोऽस्त्रेण नियोज्य चापे शरं सुपुङ्खं यमदूतकल्पं सौमित्रिरिन्द्रारिसुतस्य तस्य ससज्जबाणं युधि वज्रकल्पं तं लक्ष्मणोच्छ्रष्टममोघमेघं समापतन्तं ज्वलनप्रकाशं सुवर्णवज्रोत्तमचित्रपुङ्खं तदातिकायः समरे ददर्श तं प्रेक्षमाणः सहसातिकायो जघानबाणैर्निशितैरनेकैः स सायकस्तस्य सुपर्णवेगः तदातिकायस्य जगामपार्श्वम् तमागतं प्रेक्ष्य दत्तातिकायो बाणं प्रदीप्तान्तककालकल्पं जघान शाक्तृष्टिगदाकुठारैः शूलैर्हलैश्चाप्यविपन्नचेताः तान्यायुधान्यद्भुतविग्रहाणि मोघानि कृत्वा स शरोरिग्दीप्तः प्रगृह्य तस्यैव किरीटजुष्टं ततोऽतिकायस्य शिरोजहार तच्चिरः स शिरस्त्राणं लक्ष्मणेषु प्रपीडितं पपात सहसा भौमौ शृङ्गं हिमवतो यथा तन्तुभौमौ निपतितं दृष्ट्वा विक्षिप्तभूषणं बभोवर्व्यथिताः सर्वे हतशेषा निशाचराः ते विषण्णमुखादीनाः प्रहाराजनशत्रमाः विनेदुरुच्चैर्बहवः सहसा विस्वरैश्वरैः ततस्ते त्वरितं याता निरपेक्षा निशाचराः पुरीमभिमुखा भीता ध्रुवन्तो नायके हते प्रहष्ट्रायुक्ता बहवस्तु वानराः प्रबुद्धपद्मप्रतिमाननास्तदा
आपूजयन् लक्ष्मणमिष्टभागिनं हते रिपो भीमबले दुरासदे आतिबलमतिकायमप्रकल्पं युधि विनिपात्य स लक्ष्मणः प्रहट्टः त्वरितमथ तदा स रामपार्श्वं कपिनिवहैश्च सुपूजितो जगाम। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां युद्धकाण्डे अतिकायवधो नाम एकसप्ततितमः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।